श्री स्वामी समर्थ श्री व्यंकटेश स्तोत्रम. व्यंकटेशो वासुदेवः प्रद्युम्नो मितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्दिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्यं राजसन्मानं भुक्ति मुक्ति फलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यं प्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्द त्यक्त्वा वैकुण्ठमुत्ततं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याण अद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः. श्रीकृष्णार्पणमस्तु. श्री स्वामी समर्थ महाराज की जय.